श्री वेंकटेश्वर स्तुति मणिमाला। विश्वं सर्वमिदं चराचरमयं यः स्वेच्छया निर्ममे तच्चैतज्जननीव रक्षति सदा यः शक्तिमान् लीलया अन्ते नाशयते दशैव निखिलं यो देवराजः क्षणात् तस्मै नित्यमिदं नमो भगवते श्रीवेङ्कटेशाय मे। स्तोतुं यं प्रभवन्ति नैव निखिला वेदाच्च शास्त्राणि षट् न ब्रह्मा चतुरः सहस्रवदनः शेषोऽपि शक्तस्तदा विद्वांसः कवयः सुकाव्यनिपुणा न प्राभवन् यत्स्तवे तस्मै नित्यमिदं नमो भगवते श्रीवेङ्कटेशाय मे। चन्द्रोदयं वसुधामिमां स्रपयते स्वीयैः सुधारश्मिभिः द्वान्तं सर्वमिदं विनाश्य गगने देदीप्यते भास्करः मेघो वर्षते वात्ययं च पवनो यस्य प्रभोराज्ञया तस्मै नित्यमिदं नमो भगवते श्रीवेङ्कटेशाय मे। आन्ध्रे सुप्रथिते पुरे तिरुपतौ यस्याग्रजो विश्रुतो वासं स्वीकृतवान् विपत्रशरणं गोविन्दराजः प्रभु पद्मा पद्ममुखी चकारवसतिं मंगापुरे यत्प्रिया तस्मै नित्यमिदं नमो भगवते श्रीवेङ्कटेशाय मे। रम्ये पर्वतसप्तके विरचितो यास्यस्ति देवालयः पाषाणैः सुदृढैः विनिर्मितदृढप्रकारसंवेष्टितः उत्तुङ्गः कलशः सुवर्णखचितो यन्मन्दिरे राजते तस्मै नित्यमिदं नमो भगवते श्रीवेङ्कटेशाय मे। मत्स्यो भूतप्रथमं ततः समभवत् कर्मो वराहश्च यः प्रह्लादस्य कृते नृसिंहतनुभाग यो वामनो भार्गवः रामोऽयञ्च हरिस्तथा च सुगतो यः स्याच्च कल्किः कलौ तस्मै नित्यमिदं नमो भगवते श्रीवेङ्कटेशाय मे। ग्रामो वेङ्कटपर्वते तिरुमला वैकुण्ठलोकोपरः तत्रैतत् सकलं हिरण्यबहुलं लोकाधिकं वैभवम् आनन्दे निलये सुवर्णरचिते रम्ये विमाने स्थियः तस्मै नित्यमिदं नमो भगवते श्रीवेङ्कटेशाय मे। मूर्तिकृष्णमयी सुललिताय दृष्टिसौख्यप्रदा यामायान्ति विलोकितुं प्रतिदिनं भक्ताश्च लक्षाधिकाः स्वर्णं रत्नयुतं च हीरकमयं यस्यातुलं वैभवं तस्मै नित्यमिदं नमो भगवते श्रीवेङ्कटेशाय मे। वक्तुं दृष्टमपि प्रभुर्न मनुजो यत्प्रेरणाया ऋते नो चेत् सत्यमिदं कथं रचयितुं मादृक् जनः स्यात् प्रभुः मूकं व्याकुरुते बृहस्पतिसमं हेतादृशी यत्कृपा तस्मै नित्यमिदं नमो भगवते श्रीवेङ्कटेशाय मे। भूस्त्वं वारिकृशानुरेव मनिलः खं भास्करस्त्वं शशि विश्वं स्थावरजङ्गमात्कमिदं त्वद्रूपमेतत् खलु यद्यद्ब्रह्मतृणान्तमेतदखिलं श्रीवेङ्कटेशात्मकम् इत्येवं विधभावना शुभतमा जागर्तु शश्वत्यधि विद्यां सत्त्ववतीं प्रयच्छ भगवन् सत्कीर्तिदां मे शुभां विद्यादानपरान् गुरूनपि विभो मां सर्वदा प्रापया श्रद्धेया गुणिनो भवन्तु सुहृदो ये मां न जह्नुः क्वचित् यल्लभ्येत मया तवैव कृपया तेनास्तु दुष्टिर्मम इति श्रीवेङ्कटेश्वर स्तुति मणिमाला समाप्ता।